साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। चित्रं पटतरोर्मूले वृद्धा शिष्या गुरुरिव गुरोस्तु मौनं व्याख्यानं शिष्यास्तुच्छिन्न संशयाः। 5661, 5661, 23-ാം പഞ്ചാതി. ഓം പ്രജാപതിരഗ്നിമചിനുത സക്ഷുരപവിർഭൂത്വാ. प्रजापतिरग्निमचिनुतः सक्षुरपविर्भूत्वा। प्रजापतिरग्निमचिनुतः सक्षुरपविर्भूत्वा। അതിഷ്ഠത്തം ദേവാ बिभ्यतो नोपायन्। अधिष्ठत्तं देवा बिभ्यतो नोपायन्। अधिष्ठत्तं देवा बिभ्यतो नोपायन्। ते छन्दोभिरात्मानं छादयित्वा। ते छन्दोभिरात्मानं छादयित्वा। ते छन्दोभिरात्मानं छादयित्वा। उपायन्तच्छन्दसां छन्दस्त्वम्। उपायन्तच्छन्दसां छन्दस्त्वम्। उपायन्तच्छन्दसां छन्दस्त्वम्। ब्रह्म वै छन्दागंसि ब्रह्मणः। ब्रह्म वै छन्दागुंसि ब्रह्मणः। ब्रह्म वै छन्दागुंसि ब्रह्मणः। एतद्रूपं यत्कृष्णाजिनं कार्ष्णी। एतद्रूपं यत्कृष्णाजिनं कार्ष्णी। एतद्रूपं यत्कृष्णाजिनं कार्ष्णी। उपानहावुपमुञ्चते छन्दोभिरेवात्मानम्। उपानहावुपमुञ्चते छन्दोभिरेवात्मानम्। उपानहावुपमुञ्चते छन्दोभिरेवात्मानम्। छादयित्वाग्निमुपचरत्यात्मनो हि गुंसायै। छादयित्वाग्निमुपचरत्यात्मनो हि गुंसायै। छादयित्वाग्निमुपचरत्यात्मनो हि गुंसायै। देवनिधिर्वा एष निधीयते यदग्निरन्ये। देवनिधिर्वा एष निधीयते यदग्निरन्ये। देवनिधिर्वा एष निधीयते यदग्निरन्ये। वा वै निधिमगुप्तं विन्दन्ति न वा। वा वै निधिमगुप्तं विन्दन्ति न वा प्रति। वा वै निधिमगुप्तं विन्दन्ति न वा प्रति। वा वै निधिमगुप्तं विन्दन्ति न वा प्रति। प्रजानात्युखामाक्रामत्यात्मानमेव। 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 अधिपां कुरुते गुप्त्या अथो खल्वाहुर्नाक्रम्येति। अधिपां कुरुते गुप्त्या अथो खल्वाहुर्नाक्रम्येति। अधिपां कुरुते गुप्त्या अथो खल्वाहुर्नाक्रम्येति। नैरृत्युखा यदाक्रामेन्निर्ऋत्यै। निरृत्युखा यदाक्रामेन्निरृत्यै। निरृत्युखा यदाक्रामेन्निरृत्यै। आत्मानमपि दध्यात् तस्मान्नाक्रम्य। आत्मानमपि दध्यात् तस्मान्नाक्रम्या। आत्मानमपि दध्यात् तस्मान्नाक्रम्या। पुरुषशीर्षमुपदधाति गुप्त्या अथो यथा। पुरुषशीर्षमुपदधाति गुप्त्या अथो यथा। पुरुषशीर्षमुपदधाति गुप्त्या अथो यथा। ब्रूयाद्ब्रह्मविदो। ब्रूयादेतन्मे गोपायेति तादृगेव तत्। ब्रूयादेतन्मे गोपायेति तादृगेव तत्। ब्रूयादेतन्मे गोपायेति तादृगेव तत्। प्रजापतिर्वा अथर्वाग्निरेव। प्रजापतिर्वा अथर्वाग्निरेव। प्रजापतिर्वा अथर्वाग्निरेव। दध्यङ्गाथर्वणस्तस्येष्टकाः। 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 अस्थान्येतगं हवावतदृशिः। अस्थान्येतगं हवावतदृशिः। अस्थान्येतगं हवावतदृशिः। अभ्यनुवाचेन्द्रो दधीचो अस्तभिरिति। अभ्यानुवाचेन्द्रो दधीचो अस्तभिरिति। अभ्यानुवाचेन्द्रो अभ्यनुवाचेन्द्रो दधीचो अस्तभिरिति। अभ्यनुवाचेन्द्रो दधीचो अस्तभिरिति। यदिष्टकाभिरग्निञ्चिनोति सात्मानमेवाग्निञ्चिनुते। यदिष्टकाभिरग्निञ्चिनोति सात्मानमेवाग्निञ्चिनुते। यदिष्टकाभिरग्निञ्चिनोति सात्मानमेवाग्निञ्चिनुते। सात्मामुष्मिल्लोके भवति य एवं वेद। सात्मामुष्मिल्लोके भवति य एवं वेद। सात्मामुष्मिल्लोके भवति य एवं वेद। शरीरं वा एतदग्नेर्यच्चित्य आत्मा। शरीरं वा एतदग्नेर्यच्चित्य आत्मा। शरीरं वा एतदग्नेर्यच्चित्य आत्मा। वैश्वानरो यच्चिते वैश्वानरं जुहोति। वैश्वानरो यच्चिते वैश्वानरं जुहोति। वैश्वानरो यच्चिते वैश्वानरं जुहोति। शरीरमेव सग्स्कृत्याभ्यारोहति। शरीरमेव सद्यस्कृत्याभ्यारोहति। शरीरमेव सद्यस्कृत्याभ्यारोहति। शरीरं वा एतद्यजमानः सग्स्कुरुते। शरीरं वा एतद्यजमानः सग्स्कुरुते। शरीरं वा एतद्यजमानः सग्स्कुरुते। यदग्निञ्चिनुते यच्चिते वैश्वानरं जुहोति। यदग्निञ्चिनुते यच्चिते वैश्वानरं जुहोति। यदग्निञ्चिनुते यच्चिते वैश्वानरं जुहोति। शरीरमेव सग्स्कृत्यात्मनाभ्यारोहति। शरीरमेव सद्यस्कृत्यात्मनाभ्यारोहति। शरीरमेव सद्यस्कृत्यात्मनाभ्यारोहति। तस्मात् तस्य नावद्यन्ति जीवन्नेव। तस्मात् तस्य नावद्यन्ति जीवन्नेव। तस्मात् तस्य नावद्यन्ति जीवन्नेव। देवानप्येति वैश्वानर्यर्चा पुरीषमुपदधातीयं वै। देवानप्येति वैश्वानर्यर्चा पुरीषमुपदधातीयं वै। देवानप्येति वैश्वानर्यर्चा पुरीषमुपदधातीयं वै। अग्निर्वैश्वानरस्तस्यैषा चितिर्यत्पुरीषम्। अग्निर्वैश्वानरस्तस्यैषा चितिर्यत्पुरीषम्। अग्निर्वैश्वानरस्तस्यैषा चितिर्यत्पुरीषम्। अग्निमेव वैश्वानरं चिनुत एषा वै। अग्निमेव वैश्वानरं चिनुत एषा वै। अग्निमेव वैश्वानरं चिनुत एषा वै। अग्नेः प्रिया तनूर्यद्वैश्वानरः। अग्नेः प्रिया तनूर्यद्वैश्वानरः। अग्नेः प्रिया तनूर्यद्वैश्वानरः। वैश्वानरः। प्रियामेवास्य तनुवमवरुन्धे। प्रियामेवास्य तनुममवरुन्धे। प्रियामेवास्य तनुममवरुन्धे। अग्निस्तत्सर्गस्कृत्याग्नेर्दश च। अग्निस्तत्सर्गस्कृत्याग्नेर्दश च। अग्निस्तत्सर्गस्कृत्याग्नेर्दश च। अग्नेर्वै दीक्षया देवा विराजमाप्नुवन्। अग्नेर्वै दीक्षया देवा विराजमाप्नुवन्। अग्नेर्वै दीक्षया देवा विराजमाप्नुवन्। तिस्रो रात्रीर्दीक्षितस्या त्रिपदा विराट्। तिस्रो रात्रीर्दीक्षितस्या त्रिपदा विराट्। तिस्रो रात्रीर्दीक्षितस्या त्रिपदा विराट्। विराजमाप्नोति षड्रात्रीर्दीक्षितस्यात्। विराजमाप्नोति षड्रात्रीर्दीक्षितस्यात्। विराजमाप्नोति षड्रात्रीर्दीक्षितस्यात्। षड्वा ऋतवः संवत्सरः संवत्सरो विराट्। षड्वा ऋतवः संवत्सरः संवत्सरो विराट्। षड्वा ऋतवः संवत्सरः संवत्सरो विराट्। विराजमाप्नोति दशरात्रीर्दीक्षितस्यात्। विराजमाप्नोति दशरात्रीर्दीक्षितस्यात्। विराजमाप्नोति दशरात्रीर्दीक्षितस्यात्। दशाक्षरा विराट् विराजमाप्नोति द्वादशरात्रीर्दीक्षितस्यात्। दशाक्षरा विराट् विराजमाप्नोति द्वादशरात्रीर्दीक्षितस्यात्। दशाक्षरा विराट् विराजमाप्नोति द्वादशरात्रीर्दीक्षितस्यात्। द्वादशमासाः संवत्सरः संवत्सरो विराट्। द्वादशमासाः संवत्सरः संवत्सरो विराट्। द्वादशमासाः संवत्सरः संवत्सरो विराट्। विराजमाप्नोति त्रयोदशरात्रीर्दीक्षितस्यात्। विराजमाप्नोति त्रयोदशरात्रीर्दीक्षितस्यात्। विराजमाप्नोति त्रयोदशरात्रीर्दीक्षितस्यात्। त्रयोदशमासाः संवत्सरः संवत्सरो विराट्। त्रयोदशमासाः संवत्सरः संवत्सरो विराट्। त्रयोदशमासाः संवत्सरः संवत्सरो विराट्। विराजमाप्नोति पञ्चदशरात्रीर्दीक्षितस्यात्। विराजमाप्नोति पञ्चदशरात्रीर्दीक्षितस्यात्। विराजमाप्नोति पञ्चदशरात्रीर्दीक्षितस्यात्। पञ्चदश वा अर्धमासस्य रात्रयोर्धमासः। पञ्चदश वा अर्धमासस्य रात्रयोर्धमासशः। पञ्चदश वा अर्धमासस्य रात्रयोर्धमासशः। पञ्चदश वा अर्धमासस्य रात्रयोर्धमासशः। संवत्सर आप्यते संवत्सरो विराट्। संवत्सर आप्यते संवत्सरो विराट्। संवत्सर आप्यते संवत्सरो विराट्। विराजमाप्नोति सप्तदशरात्रीर्दीक्षितस्यात्। विराजमाप्नोति सप्तदशरात्रीर्दीक्षितस्यात्। विराजमाप्नोति सप्तदशरात्रीर्दीक्षितस्यात्। द्वादशमासाः पञ्चर्तवः स संवत्सरः संवत्सरो विराट्। द्वादशमासाः पञ्चर्तवः स संवत्सरः संवत्सरो विराट्। द्वादशमासाः पञ्चर्तवः स संवत्सरः संवत्सरो विराट्। विराजमाप्नोति चतुर्विंशतिकं रात्रीर्दीक्षितः। विराजमाप्नोति चतुर्विंशतिकं रात्रीर्दीक्षितः। विराजमाप्नोति चतुर्विंशतिकं रात्रीर्दीक्षितः। स्यात्। चतुर्विंशतिरर्धमासाः संवत्सरः संवत्सरो विराट्। चतुर्विंशतिरर्धमासा संवत्सरः संवत्सरो विराट्। चतुर्विंशतिरर्धमासा संवत्सरः संवत्सरो विराट्। विराजमाप्नोति त्रिविंशतगं रात्रिर्दीक्षितः स्यात्। विराजमाप्नोति त्रिविंशतगं रात्रिर्दीक्षितः स्यात्। विराजमाप्नोति त्रिविंशतगं रात्रिर्दीक्षितः स्यात्। त्रिविंशदक्षरा विराट् विराजमाप्नोति मासं दीक्षितः स्यात्। षडक्षरा विराट् विराजमाप्नोति मासं दीक्षितः स्यात्। षडक्षरा विराट् विराजमाप्नोति मासं दीक्षितः स्यात्। यो मासः स संवत्सरः संवत्सरो विराट्। यो मासः स संवत्सरः संवत्सरो विराट्। यो मासः स संवत्सरः संवत्सरो विराट्। विराजमाप्नोति चतुरो मासो दीक्षितः स्यात् चतुरो वै। विराजमाप्नोति चतुरो मासो दीक्षितः स्यात् चतुरो वै। विराजमाप्नोति चतुरो मासो दीक्षितः स्यात् चतुरो वै। एतं मासो वसवो बिभारुस्ते पृथिवीमाजयन्। एतं मासो वसवो बिभरुस्ते पृथिवीमाजयन्। एतं मासो वसवो बिभरुस्ते पृथिवीमाजयन्। गायत्रीं छन्दोष्टौ रुद्रास्ते अन्तरिक्षमाजयन्। गायत्रीं छन्दोष्टौ रुद्रास्ते अन्तरिक्षमाजयन्। गायत्रीं छन्दोष्टौ रुद्रास्ते अन्तरिक्षमाजयन्। त्रिष्टुभं छन्दो द्वादशादित्यास्ते दिवमाजयन्। त्रिष्टुभं छन्दो द्वादशादित्यास्ते दिवमाजयन्। त्रिष्टुभं छन्दो द्वादशादित्यास्ते दिवमाजयन्। जगतीं छन्दस्ततो वैते व्यावृतम्। जगतीं छन्दस्ततो वैते व्यावृतम्। जगतीं छन्दस्ततो वैते व्यावृतम्। अगच्छन् श्रैष्ठ्यं देवानां तस्मात्। अगच्छन् श्रैष्ठ्यं देवानां तस्मात्। अगच्छन् श्रैष्ठ्यं देवानां तस्मात्। द्वादशमासो भृत्वाग्निं चिन्वीत। द्वादशमासो भृत्वाग्निं चिन्वीत। द्वादशमासो भृत्वाग्निं चिन्वीत। द्वादशमासाः संवत्सरः संवत्सरोऽग्निश्चित्यः। द्वादशमासाः संवत्सरः संवत्सरोऽग्निश्चित्यः। द्वादशमासाः संवत्सरः संवत्सरोऽग्निश्चित्यः। तस्याहोरात्राणीष्टका आप्तेष्टकमेनं चिनुते। तस्याहोरात्राणीष्टका आप्तेष्टकमेनं चिनुते। तस्याहोरात्राणीष्टका आप्तेष्टकमेनं चिनुते। अथो व्यावृतमेव गच्छति श्रैष्ठ्यगं समानानाम्। अथो व्यावृतमेव गच्छति श्रैष्ठ्यगं समानानाम्। अथो व्यावृतमेव गच्छति श्रैष्ठ्यगं समानानाम्। स्यात्त्रयोदश त्रिविंशतगं रात्रिर्दीक्षितः स्याद्वैते अष्टाविंशतिश्च। त्रयोदश त्रिविंशतगं रात्रिर्दीक्षितः स्याद्वैते अष्टाविंशतिश्च। त्रयोदश त्रिविंशतगं रात्रिर्दीक्षितः स्याद्वैते अष्टाविंशतिश्च। स्वर्गाय वा एष लोकाय चीयते। स्वर्गाय वा एष लोकाय चीयते। स्वर्गाय वा एष लोकाय चीयते। यदग्निस्तय्यन्नान्वा यद्यदग्निस्तय्। यदग्निस्तंयन्नान्वारोहेत् सुवर्गाल्लोकात्। यजमानो हीयेत पृथिवीमाक्रमिषम्। प्राणो मामासीदन्तरिक्षम्। आक्रमिषं प्रजा मामासीत्। दिवमाक्रमिषगं सुवरगन्मेत्याहैष वै। अग्नेरन्वारोहस्तेनैवैनमन्वारोहति। स्वर्गस्य लोकस्य समष्ट्यै यत्पक्षसंमिताम्। निनुयात् कनीयागं संयज्ञक्रतुमुपेयात्। पापीयस्य स्यात्मनः प्रजा स्यात्। वेदि संमितां मिनोति ज्यायागं समेव। यज्ञक्रतुमुपैति नास्यात्मनः पापीयसी। प्रजा भवति साहस्रं चिन्वीत प्रथमं चिन्वानः। सहस्रसंमितो वा अयं लोक इममेव। लोकमभिजयति द्विषाहस्रं चिन्वीत। द्वितीयं चिन्वानो द्विषाहस्रं वै। अन्तरिक्षमन्तरिक्षमेवाभिजयति। त्रिषाहस्रं चिन्वीत तृतीयं चिन्वानः। त्रिषाहस्रो वा असौ लोको मुमेव। लोकमभिजयति जानुदघ्नं चिन्वीत। प्रथमं चिन्वानो गायत्र्यैवेमल्लोकमभ्यारोहति। प्रथमं चिन्वानो गायत्र्यैवेमल्लोकमभ्यारोहति। अभिदघ्नं चिन्वीत द्वितीयं चिन्वानः। नाभिदघ्नं चिन्वीत द्वितीयं चिन्वानः। नाभिदघ्नं चिन्वीत द्वितीयं चिन्वानः। दृष्टुभैवान्तरिक्षमभ्यारोहति। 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 ग्रीवदघ्नं चिन्वीत तृतीयं चिन्वानः। ग्रीवदघ्नं चिन्वीत तृतीयं चिन्वानः। ग्रीवदघ्नं चिन्वीत तृतीयं चिन्वानः। जगत्यैवामुल्लोकमभ्यारोहति। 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 नाग्निं चित्वा रामामुपेयादयोनौ रेतः। नाग्निं चित्वा रामामुपेयादयोनौ रेतः। नाग्निं चित्वा रामामुपेयादयोनौ रेतः। धास्यामीति न द्वितीयं चित्वान्यस्य। दास्यामीति न द्वितीयं चित्वान्यस्य। दास्यामीति न द्वितीयं चित्वान्यस्य। स्त्रियमुपेयान्न तृतीयं चित्वा काञ्चन। प्रियमुपेयान्न तृतीयं चित्वा काञ्चन। स्त्रियमुपेयान्न तृतीयं चित्वा काञ्चन। उपेयाद्रेतो वा एतन्निधत्ते यदग्निं चिनुते। उपेयाद्रेतो वा एतन्निधत्ते यदग्निं चिनुते। उपेयाद्रेतो वा एतन्निधत्ते यदग्निं चिनुते। यदुपेयाद्रेतसा व्यध्येताथो खल्वाहुः। यदुपेयाद्रेतसा व्यध्येताथो खल्वाहुः। यदुपेयाद्रेतसा व्यध्येताथो खल्वाहुः। अप्रजस्यन्तद्यन्नोपेयादिति यत्रेतसि च रेतसि च। अप्रजस्यं तद्यन्नोपेयादिति यत्रेतसि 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 च। उपदधाति ते एव यजमानस्य रेतः। उपदधाति ते एव यजमानस्य रेतः। उपदधाति ते एव यजमानस्य रेतः। बिभृतस्तस्मादुपेयाद्रेतसो स्कन्दाय। बिभृतस्तस्मादुपेयाद्रेतसो स्कन्दाय। बिभृतस्तस्मादुपेयाद्रेतसो स्कन्दाय। त्रीणि वावरेतागंसि पिता पुत्रः। त्रीणि वावरेतागंसि पिता पुत्रः। त्रीणि वावरेतागंसि पिता पुत्रः। पौत्रो यद्वेरेतसि चावुपदध्यात्। पौत्रो यद्वेरेतसि चावुपदध्यात्। पौत्रो यद्वेरेतसि चावुपदध्यात्। रेतोऽस्य विच्छिन्द्यात् तिस्र उपदधाति। रेतोऽस्य विच्छिन्द्यात् तिस्र उपदधाति। रेतोऽस्य विच्छिन्द्यात् तिस्र उपदधाति। रेतथः सन्तत्या इयं वावप्रथमा। रेतसः सन्तत्या इयं वावप्रथमा। रेतसः सन्तत्या इयं वावप्रथमा। रेतसिग्वाग्वा इयं तस्मात्। रेतसिग्वाग्वा इयं तस्मात्। रेतसिग्वा। वाग्वा इयं तस्मात् पश्यन्ति मां पश्यन्ति वाचं वदन्ति। पश्यन्ति मां पश्यन्ति वाचं वदन्ति। पश्यन्ति मां पश्यन्ति वाचं वदन्ति। अन्तरिक्षं द्वितीया प्राणो वा अन्तरिक्षम्। अन्तरिक्षं द्वितीया प्राणो वा अन्तरिक्षम्। अन्तरिक्षं द्वितीया प्राणो वा अन्तरिक्षम्। तस्मान्नान्तरिक्षं पश्यन्ति न प्राणमसौ। तस्मान्नान्तरिक्षं पश्यन्ति न प्राणमसौ। तस्मान्नान्तरिक्षं पश्यन्ति न प्राणमसौ। तृतीया चक्षुर्वा असौ तस्मात्। तृतीया चक्षुर्वा असौ तस्मात्। तृतीया चक्षुर्वा असौ तस्मात्। पश्यन्त्यमूं पश्यन्ति चक्षुर्यजुषेमाम्। पश्यन्त्यमूं पश्यन्ति चक्षुर्यजुषेमाम्। पश्यन्त्यमूं पश्यन्ति चक्षुर्यजुषेमाम्। छामोञ्जोपदधाति मनसा मध्यमाम्। छामोञ्जोपदधाति मनसा मध्यमाम्। छामोञ्जोपदधाति मनसा मध्यमाम्। एषां लोकानां क्लृप्त्या अथो प्राणानाम्। एषां लोकानां क्लृप्त्या अथो प्राणानाम्। एषां लोकानां क्लृप्त्या अथो प्राणानाम्। इष्टो यज्ञो भृगुभिराशीर्दा वसुभिः। इष्टो यज्ञो भृगुभिराशीर्दा वसुभिः। इष्टो यज्ञो भृगुभिराशीर्दा वसुभिः। तस्य त इष्टस्य वीतस्य द्रविणेह भक्षीयेत्याह। तस्य त इष्टस्य वीतस्य द्रविणेह भक्षीयेत्याह। तस्य त इष्टस्य वीतस्य द्रविणेह भक्षीयेत्याह। सुतशस्त्रे एवैतेन दुहे पिता मातरिश्वा। स्तुतशस्त्रे एवैतेन दुहे पिता मातरिश्वा। स्तुतशस्त्रे एवैतेन दुहे पिता मातरिश्वा। अच्छिद्रा पदाधा अच्छिद्रा उशिजः। अच्छिद्रा पदाधा अच्छिद्रा उशिजः। अच्छिद्रा पदाधा अच्छिद्रा उशिजः। पदानुतक्षुः सोमो विश्वविन्नेता। पदानुतक्षुः सोमो विश्वविन्नेता। पदानुतक्षुः सोमो विश्वविन्नेता। नेषद्बृहस्पतिरुक्थामदानि शगंसिषदित्याह। नेषद्बृहस्पतिरुक्थामदानि शगंसिषदित्याह। नेषद्बृहस्पतिरुक्थामदानि शगंसिषदित्याह। एतद्वा अग्नेरुक्थं तेनैवैनमनुषगंसति। एतद्वा अग्नेरुक्थं तेनैवैनमनुषगंसति। एतद्वा अग्नेरुक्थं तेनैवैनमनुषगंसति। विनुया तृतीयं चिन्वानस्त्रियं पौत्रश्च वै सप्त च। विनुया तृतीयं चिन्वानस्त्रियं पौत्रश्च वै सप्त च। विनुया तृतीयं चिन्वानस्त्रियं पौत्रश्च वै सप्त च। सूयते वा एषोऽग्नीनां यौखायाम्। सूयते वा एषोऽग्नीनां यौखायाम्। सूयते वा एषोऽग्नीनां यौखायाम्। भ्रियते यदधः सादयेद्गर्भाः। भ्रियते यदधः सादयेद्गर्भाः। प्रपादुकास्युरथो यथा सवात्। प्रपादुकास्युरथो यथा सवात्। प्रपादुकास्युरथो यथा सवात्। प्रत्यवरोहति तादृगेव तादसन्धि प्रत्यवरोहति तादृगेव तादा प्रत्यवरोहति तादृगेव तदा सन्धि साधयति। प्रत्यवरोहति तादृगेव तदा सन्धि साधयति। प्रत्यवरोहति तादृगेव तदा सन्धि साधयति। गर्भाणां धृत्या अप्रपादायाथो सवमेवैनं करोति। गर्भाणां धृत्या अप्रपादायाथो सवमेवैनं करोति। गर्भाणां धृत्या अप्रपादायाथो सवमेवैनं करोति। गर्भो वा एष यदुःख्यो योनिःशिक्यम्। गर्भो वा एष यदुःख्यो योनिःशिक्यम्। गर्भो वा एष यदुःख्यो योनिःशिक्यम्। यच्छिक्या दुःखान्निरूहेद्योनेर्गर्भम्। यच्छिक्या दुःखान्निरूहेद्योनेर्गर्भम्। यच्छिक्या दुःखान्निरूहेद्योनेर्गर्भम्। निर्हण्यात् षडुद्यामगं शिक्यं भवति। निर्हण्यात् षडुद्यामगं शिक्यं भवति। निर्हण्यात् षडुद्यामगं शिक्यं भवति। षोढाविहितो वै पुरुष आत्मा च। षोढाविहितो वै पुरुष आत्मा च। षोढाविहितो वै पुरुष आत्मा च। शिरश्च चत्वार्यङ्गान्यात्मन्नेवैनं बिभर्ति। शिरश्च चत्वार्यङ्गान्यात्मन्नेवैनं बिभर्ति। शिरश्च चत्वार्यङ्गान्यात्मन्नेवैनं बिभर्ति। प्रजापतिर्वा एष यदग्निस्तस्योखा च। प्रजापतिर्वा एष यदग्निस्तस्योखा च। प्रजापतिर्वा एष यदग्निस्तस्योखा च। उलूखलं च स्तनौ तावस्य प्रजा उपजीवन्ति। उलूखलं च स्तनौ तावस्य प्रजा उपजीवन्ति। उलूखलं च स्तनौ तावस्य प्रजा उपजीवन्ति। यदुखाञ्चोलूखलं चोपदधाति। यदुखाञ्चोलूखलं चोपदधाति। यदुखाञ्चोलूखलं चोपदधाति। ताभ्यामेव यजमानो मुष्मिल्लोके एग्निन्दुहे। ताभ्यामेव यजमानो मुष्मिल्लोके एग्निन्दुहे। ताभ्यामेव यजमानो मुष्मिल्लोके एग्निन्दुहे। संवत्सरो वा एष यदग्निस्तस्य। संवत्सरो वा एष यदग्निस्तस्य। संवत्सरो वा एष यदग्निस्तस्य। त्रेधा विहिता इष्टकाः प्राजापत्याः। त्रेधा विहिता इष्टकाः प्राजापत्याः। त्रेधा विहिता इष्टकाः प्राजापत्याः। वैष्णवीर्वै विश्वकर्मणिरहोरात्राण्येवास्य। वैष्णवीर्वै विश्वकर्मणिरहोरात्राण्येवास्य। वैष्णवीर्वै विश्वकर्मणिरहोरात्राण्येवास्य। प्राजापत्याय दुःख्यं बिभर्ति प्राजापत्या एव। प्राजापत्याय दुःख्यं बिभर्ति प्राजापत्या एव। प्राजापत्याय दुःख्यं बिभर्ति प्राजापत्या एव। तदुपधत्ते यत्समिध आदधाति। तदुपधत्ते यत्समिध आदधाति। तदुपधत्ते यत्समिध आदधाति। वैष्णवा वै वनस्पतयो वैष्णवीरेव। वैष्णवा वै वनस्पतयो वैष्णवीरेव। वैष्णवा वै वनस्पतयो वैष्णवीरेव। तदुपधत्ते यदिष्टकाभिरग्निञ्चिनोतीयं वै। तदुपधत्ते यदिष्टकाभिरग्निञ्चिनोतीयं वै। तदुपधत्ते यदिष्टकाभिरग्निञ्चिनोतीयं वै। विश्वकर्मा वैश्वकर्मणीरेव तदुपधत्ते। विश्वकर्मा वैश्वकर्मणीरेव तदुपधत्ते। विश्वकर्मा वैश्वकर्मणीरेव तदुपधत्ते। तस्मादाहुस्त्रिवृदग्निरिति तं वै। तस्मादाहुस्त्रिवृदग्निरिति तं वै। तस्मादाहुस्त्रिवृदग्निरिति तं वै। एतं यजमान एव चिन्वीत यदस्य। एतं यजमान एव चिन्वीत यदस्य। एतं यजमान एव चिन्वीत यदस्य। अन्यश्चिनुयाद्यत्तं दक्षिणाभिर्नराधयेत्। अन्यश्चिनुयाद्यत्तं दक्षिणाभिर्नराधयेत्। अन्यश्चिनुयाद्यत्तं दक्षिणाभिर्नराधयेत्। अग्निमस्य वृञ्जीतयोऽस्याग्निञ्चिनुयात्। अग्निमस्य वृञ्जीतयोऽस्याग्निञ्चिनुयात्। अग्निमस्य वृञ्जीतयोऽस्याग्निञ्चिनुयात्। तं दक्षिणाभिराधयेदग्निमेव तत्स्पृणोति। तं दक्षिणाभिराधयेदग्निमेव तत्स्पृणोति। तं दक्षिणाभिराधयेदग्निमेव तत्स्पृणोति। षोढाविहितो वै वैष्णवीरन्यो विगंशतिश्च। विहितो वै वैष्णवीरन्यो विगंशतिश्च। षोढाविहितो वै वैष्णवीरन्यो विगंशतिश्च। प्रजापतिरग्निमचिनुत। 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 हरिः ओम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर। हरिः ओम्।